ॐ विष्णुर्विष्णुर्विष्णुर्हरिर्हरिर्हरिः ॐ नमः परमात्मने श्री प्राण पुरुषोत्तमस्य विष्णोराज्ञा परवर्तमानस्य अद्य श्री ब्रह्मणोनि द्वितीय प्रार्थे श्री श्वेतवाराह कल्पे देवस्वतमन्वन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथम चरणे जम्बू द्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे ऋषिकेश क्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे अमुक मासे माघ मासे कृष्णपक्षे द्वादश्यां तिथौ बुधवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चंद्र भौम बुध गुरु शुक्र शनिषु एवं ग्रह गुण विशेषण विशिष्टायां सुपुण्यतिथौ मम यजमानः स्वस्ति श्रीमान् श्री शाण्डिल्य गोत्रोत्पन्नः श्री हरिओम तिवारी भागु हरि बनारस निवासिनः जन्मदिवसस्य अवसरे आयु आरोग्य ऐश्वर्यादि वृद्ध्यर्थं तथा च सर्वमङ्गल कामना हेतवे आदौ गुरुपूजनं तदनन्तर भगवान् आनन्देश्वर शिवलिङ्गोपरि रुद्राभिषेक कर्मणि तदनन्तर गोपूजन संकल्पं च अहं करिष्ये। ॐ जाग्रतो दूरमुदेति देवं तदुषुतश्च तथैव दूरङ्गमं ज्योतिखां ज्योतिरे कंतन्ने मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु विष्णवे नमः। ॐ हरिः ॐ हरिः ॐ ॐ पयः पृथिव्यां पयो खदिगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिसः सन्तु मह्यम्। ॐ भूर्वस्वा श्री भगवते सां सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानम्। ॐ दधिक्रावणोऽकारिकं कृष्णोरश्वश वाजिनः। ॐ भूर्वस्वा श्री भगवते साम सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। श्री भगवते साम सदाशिवाय नमः। तदनन्तरं घृतस्नानम्। ॐ घृतं विक्षे घृतमसि यो निर्घृतेष्टो घृतमशधाम अनुखतमावहामाद स्वाहा घृतं वृखवक्ष्यभ्यम्। ॐ भूर्वस्वा श्री भगवते साम सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं मधुस्नानम्। ॐ मधुवातारिता ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तो खदेः मधुनक्तमतो ससो मधुमतपार्थ्योगुङ्ग्रजः मधुद्योरस्तु नः पिता। ॐ भूर्वस्वा श्री भगवते साम सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं शर्करास्नानम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्वस्वा श्री भगवते साम सदाशिवाय नमः। शर्करास्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसा सरस्वती तु पञ्चदासो देशे भवत्सरिता। ॐ भूर्वस्वा श्री भगवते साम सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे यमुने शिवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यतां श्री श्याम सदाशिवार्पणमस्तु। नमः। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमो नमः। हस्तप्रक्षालनं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ भूर्भुवस्वा श्री सद्गुरुदेवे नमः। ध्याये ध्यानं समर्पयामि। ध्याये ध्यानं समर्पयामि। पाद्यादिभिः सम्पूज्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वाखनस्त्वाम् इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् क्षमादमुच्यत। ॐ भूर्भुवस्वा श्री सद्गुरुदेवाय नमः। चन्दनां ते अक्षतां समर्पयामि। धूपं आग्रहापयामि। प्रत्यक्षदीपं दर्शयामि। श्री सद्गुरुदेवाय नमो नमः। हस्तप्रक्षालनं। हस्तप्रक्षालनार्थे नैवेद्यं निवेदयामि। ॐ भूर्भुवस्वा श्री सद्गुरुदेवाय नमः। नैवेद्यं निवेदयामि। नैवेद्यान्ते आत्मनं जलं समर्पयामि। तदनन्तरम् आराटिक्यं कारयतः। ॐ चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निर्जायत कदली गर्भशम्भूतं कर्पूरं तु प्रदीपितम् आरातिक्यम् अहं कुर्वे पश्यमि वरदो भवः। ॐ भूर्भुवस्वा श्री सद्गुरुदेवाय नमः। आरातिक्यं समर्पयामि। आरातिक्यान्ते प्रार्थना कारयतः। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो सद्गुरुः प्रचोदयात्। ॐ भूर्भुवः श्री सद्गुरुदेवाय नमो नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि, नमस्करोमि। हे गुरुदेव। बोलो सद्गुरुदेव भगवान की जय हो। केशवाय नमः, नारायणाय नमः, माधवाय नमः, ऋषिकेशाय नमः, प्रक्षालनं हरिः ओम। ॐ या श्री स्वयं स्फुरणां भुवनेश्वर लक्ष्मी पापात्मनां सिद्ध्यां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवश्च लज्जातां त्वां नतास्म परिपालय देवी विश्वं गुरुभ्यो नमः। चरणकमलयोधि हरे ध्यानं समर्पयामि। पाद्यादिभिः सम्पूज्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वाकन त्वां इन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विदुहानक्षमादमुच्यता। ॐ भूर्भुवस्वागं गोभ्यो नमः। चन्दनानुलेपनं समर्पयामि। चन्दनानुलेपनान्ते अक्षतान् समर्पयामि। गोभ्यो नमः। धूपं आग्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यं निवेद्यामि। नैवेद्यान्ते आत्मनं जलं तदनन्तरम् अखण्डऋतुफलं समर्पयामि। ॐ जाः फलिनीरफला पुष्पाजाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसः। हरिः ओं गो गोभ्यो नमः। अखण्डऋतुफलानि समर्पयामि। मातरा सर्वभूतानां गावा सर्वसुखप्रदा बुद्धिम् आकाङ्क्षां पुंसां नित्यं कार्या प्रदक्षिणा हस्तप्रक्षालनपूर्वकम् आरार्तिक्यं कारीतः। ॐ चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायतः। कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपितम् आरार्तिक्यम् अहं कुर्वे पश्यामि वरदो भव। ॐ भूर्भुवस्वः गो गोभ्यो नमः। सुरभ्ये नमः। जगन्मातायै नमो नमः। आरार्तिक्यं समर्पयामि। आरार्तिक्यान्ते पुनः नमस्कारान् समर्पयामि। मातरा सर्वभूतानां गावा सर्वसुखप्रदा बुद्धिम् आकाङ्क्षां पुंसां नित्यं कार्या प्रदक्षिणा भूर्भुवस्वागो गोभ्यो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। दुर्गौ माता की जय। सद्गुरुदेव भगवान की जय। गंगे मैया की जय। ॐ नमः पार्वती पतये। हर हर महादेव शंभो।